नमस्ते मित्राणि, शुभसन्ध्या। संस्कृत पेडागोजि सम्पर्के सम्प्रति वयं चर्चां कुर्मः। सत्रमिदं ये खलु CHD अर्थात् काण्ट्राक्चुवल् हैस्कूल् टीचर् निमित्तं सिद्धतां कुर्वन्ति तेषां कृते उपयोगी अस्ति। OSSTET निमित्तं ये सिद्धतां कुर्वन्ति तेषां कृते उपयोगी अस्ति। पुनश्च CTET निमित्तमपि ये सिद्धतां कुर्वन्तः सन्ति तेषां सर्वेषां कृते सत्रमिदम् अत्यन्तं महत्त्वपूर्णम् अस्ति। ते प्रारम्भं कुर्मः अद्यतनसत्रं। ततः पूर्वमपि वयं चतुर्णाम् अभ्याससत्राणाम् अभ्यासपत्राणाम् अभ्यासं कृतवन्तः। यत् भवन्तः न दृष्टवन्तः तर्हि ऐ बटन् मध्ये लिङ्क् अस्ति, तत्र गत्वा भवन्तः द्रष्टुम् अर्हन्ति एव। एतदस्ति सामान्यसूचना एव। ये OSSTT निमित्तं सिद्धतां कुर्वन्ति तेषां तु संस्कृतविषयस्य कक्षा प्रत्यहं सायङ्काले 6:00 एव चलति। भवन्तः प्रत्यहं सायं 6:00 चैनल् विजिट् कृत्वा एव पठितुम् अर्हन्ति। तथैव CHT 20-22 वर्षार्थं ये सिद्धतां कुर्वन्तः सन्ति तेषां कृते अपि प्रत्यहं मुक्तरूपेण कक्षा चलति संस्कृतस्य सायङ्काले एव। भवन्तः तदपि द्रष्टुम् अर्हन्ति। इदानीं प्रारम्भं कुर्मः। प्रथमं प्रश्नं पश्यामः। पेडागोजि सम्पर्कात् एव अस्ति। एकं पाठं समाप्य पाठे स्थितान् विभिन्न उपकरणानि विशिष्य पदानि अनुसन्धाय प्रदत्तमञ्जूषायां लेखितुं छात्रान् निर्दिशति। एतदस्ति उदाहरणम्। अर्थात् सामान्यरूपेण वदामि, शिक्षकः एकः विषयः पाठितः एव। एकां कथां शिक्षकः पाठयति। पाठनात् परं तत्र ये विशिष्य पदानि सन्ति तत्र भिन्नभिन्नमञ्जूषा करोति, प्रकोष्ठं करोति। तत्र मञ्जूषा मध्ये विशिष्य पदानि तत्र अनुसन्धानं कृत्वा स्थापयितुं वदति, निर्देशं ददाति। एवं पाठनशैली कस्य उदाहरणम् अस्ति? व्याकरणनियमानां रटनस्य, व्याकरणस्य अध्यापनस्य, व्याकरण अनुवादपद्धत्याः, सन्दर्भव्याकरणं। विकल्पानाम् अर्थं सामान्यरूपेण सूचयामि। व्याकरणनियमान् रटनं भवति अवरोह पद्धति, आरोह अवरोह पद्धति। प्रारम्भिकसमये तत्र नियमः वदति, अतः एषापि अशुद्धं भवति। व्याकरण अध्यापनस्य, व्याकरणं तु यत् अध्यापनं भवति, अतः व्याकरण अध्यापनस्य का पद्धतिः इति प्रश्नः अस्ति, अतः द्वितीयविकल्पः अपि नास्ति। तृतीयप्रश्नः अस्ति व्याकरण अनुवादपद्धत्याः। व्याकरण अनुवादपद्धतिः इत्युक्ते ट्रान्स्लेशन् मेथड्। अत्र तु ट्रान्स्लेशन् शिक्षकः न करोति, अतः एषापि असमीचीनं उत्तरं भवति। अतः सम्यक् उत्तरं भवति सन्दर्भव्याकरणम्। अर्थात् सन्दर्भ इत्युक्ते विषययुक्तः। यः विषययुक्तः अस्ति सः एव सन्दर्भयुक्तः अस्ति। विशेष्यपदानां स्वतन्त्ररूपेण मञ्जूषा मध्ये, क्रियावाचकविशेष्याणां स्वतन्त्रप्रकोष्ठमध्ये। अतः सम्यक् उत्तरम् अत्र भवति सन्दर्भव्याकरणम् इति। परवर्ती प्रश्नं पश्यामः। अधोलिखितेषु किम् एका अवचेतना प्रक्रिया अस्ति? अत्र भ्रमवशात् का एका इति स्थाने किम् एकम् अभवत्। अधोलिखितेषु किम् एका अवचेतनप्रक्रिया अस्ति? अवचेतनप्रक्रिया कस्य अस्ति? यस्य प्रयोगः वालै भावसम्प्रेषणार्थं क्रियते। भावसम्प्रेषणार्थम् एतासु का एका अवचेतनप्रक्रिया अस्ति। अवचेतन इत्युक्ते यत्र अस्माकं चेतना न भवति, ज्ञानं न भवति, वयं किं कुर्मः यद् न जानीमः। यथा जनाः रात्रिकाले शयनसमये किं कुर्वन्ति तद् न जानन्ति, तदेव अस्ति अवचेतनप्रक्रिया। अवचेतनप्रक्रियाः का एका अंशः अस्ति। 4 विकल्पाः सन्ति, सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति। भाषा अधिगमः, भाषा अधिग्रहणं, द्वितीयभाषा, भाषाक्षमता। अत्र यदि सम्यक् उत्तरं वयं वदामः तर्हि द्वितीयविकल्पः एव भवति। भाषा अधिग्रहणं भवति। अधिग्रहणम् इत्युक्ते भाषाग्रहणं कुर्वन्ति। अवचेतनप्रक्रियायां भाषाछात्राणां ग्रहणं भवति। ते यत्किमपि पठन्ति तत्सर्वं ते ग्रहणं कुर्वन्ति। कदा किं भवति ते न जानन्ति एव। कश्चन सम्यक् शब्दस्य प्रयोगं करोति, कः अशुद्धशब्दस्य प्रयोगं करोति, एतस्मिन् विषये तेषां ध्यानं न भवति। ते सर्वमेव ग्रहणं कुर्वन्ति। अतः भाषा अधिग्रहणं वालाः अवचेतनप्रक्रियायाम् एव भवति। अधिगमः इत्युक्ते सम्पूर्णरूपेण ज्ञानं, शुद्धं वाक्यं किम् अस्ति, अशुद्धं वाक्यं किम् अस्ति, कः शब्दः साधुः, कः शब्दः असाधुः, एतेषां विषये ज्ञानं कुत्र भवति इत्युक्ते भाषा अधिगमे भवति। द्वितीयभाषा अपि तथैव अस्ति। प्रथमविकल्पः न भवति, द्वितीयविकल्पः अपि न भवति। भाषाक्षमता सम्पूर्णरूपेण यदा ज्ञानं भवति तदा भाषाक्षमता आगच्छति। अतः अत्र सम्यक् उत्तरं भवति भाषा अधिग्रहणम् इति। तृतीयप्रश्नं पश्यतु। भवान् शिक्षकरूपेण कथं छात्रान् पठनविषये रुचिं वर्धयितुं शक्नोति? सामान्यरूपेण एव यदि भवान् एकः शिक्षकः अस्ति, शिक्षकत्वेन भवान् छात्राणां कथं विषयपाठने रुचिं वर्धयिष्यति? तस्य पाठ्यपुस्तकस्य मात्रं पठितुं निर्दिश्य
केवलं छात्राणां कृते वदिष्यति यत् पुस्तके अस्ति तावदेव पठतु, अथवा पाठनं कारयित्वा सारांशानां कण्ठस्थीकरणं सम्पूर्णविषयं पाठयिष्यति, अन्ते एव सारांशमेव वदिष्यति। तेन रुचि उत्पादकानां वयोपयोगी वालसाहित्यानाम् उपयोगेन यत् रुचि उपयोगी अस्ति, छात्राणां कृते यत्किमपि आवश्यकम् अस्ति तदेव साहित्यस्य बालसाहित्यस्य प्रयोगं कृत्वा। चतुर्थविकल्पः अस्ति पाठस्य मातृभाषया अनुवादं कृत्वा प्रश्नानाम् उत्तराणि अधिगन्तुं निर्दिश्य। प्रश्न उत्तराणां केवलं कक्षायां कारयिष्यति, तेन छात्राणां रुचिः वर्धिष्यति। सामान्यरूपेण यदि चिन्तयामः, अहं यदि एकः छात्रः भवामि तर्हि मम कृते किं रोचकरं भवति, यदि बालसाहित्यं कथा कविताः यदि अहं शृणोमि कक्षासु तर्हि मम एव पठने रुचिः आगच्छति। अतः सम्यक् उत्तरं, यदि एकः भाषाशिक्षकरूपेण छात्राणां पठनविषये कदा रुचिः आगच्छति, यदा वयं तेषां वय अनुगुणम्, अर्थात् तृतीयश्रेणीकक्षायाः छात्रः अस्ति तस्य कृते वयं पञ्चतन्त्रस्य एकां कथां श्रावयामः, तथैव कथा कविताः इत्यादि श्रावयित्वा छात्राणां पठने वयं रुचि उत्पादयितुं शक्नुमः एव। सम्यक् विकल्पः अत्र तृतीयविकल्पः अस्ति। परवर्ती प्रश्नं गच्छामः। छात्राणां भाषा अधिगमस्य स्तरस्य आकलनं कर्तुं निम्नलिखिते उपायेषु कः सहायकः भवेत्। अर्थात् ये छात्राः सन्ति तेषां भाषा अधिगमस्य स्तरस्य आकलनं कर्तुं निम्नलिखितेषु कः सहायकः। एकस्य स्मृतिगतकवितायाः शारीरिक अभिनयेन सह उच्चारणं, एकं गीतं वदामः तदनन्तरं वदामः एतद् गीतमेव भवन्तः अभिनयेन सह श्रावयन्तु, अनेन भाषा अधिगमस्य स्तरम् आकलयितुं शक्नुमः वा इति प्रश्नः अस्ति। द्वितीयप्रश्नः अस्ति तेषां मातृभाषायाः पाठस्य अनुवादः, यः कोऽपि पाठः अस्ति तस्य मातृभाषया अनुवादं करोतु, तद् वदामः। स्वतन्त्रतया तेषां विचाराणाम् आदानप्रदानस्य स्वकल्पनायाः अभिव्यक्तेः अवसरप्रदानं, कवितायाः काव्यशास्त्रीयतत्त्वानां छात्रैः शोधनम्। एवं प्रकारेण चत्वारः विकल्पाः सन्ति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति। प्रश्नः अस्ति छात्राणां भाषा अधिगमम्, अर्थात् छात्राः कियत् भाषाम् अधीतवन्तः, तेषां भाषाज्ञानं कियत् अस्ति, एतत् ज्ञातुं भवान् किं करिष्यति इति प्रश्नः अस्ति। अत्र समीचीनविकल्पः भवति तृतीयविकल्पः, स्वतन्त्रतया तेषां विचाराणाम् आदानप्रदानस्य स्वकल्पनायाः अभिव्यक्तेः अवसरप्रदानं। छात्राः किं जानन्ति, तेषां चिन्तने किम् अस्ति, एतेषां विषये एव ज्ञानं प्रदानम् आदानप्रदानमेव यत्र मुख्यलक्ष्यमेव भवति। अतः स्वतन्त्रतया तेषां विचाराणाम् आदानप्रदानं पुनश्च स्वकल्पनायाः अभिव्यक्तेः अवसरप्रदानमेव अस्माकं लक्ष्यं भवेत्। विषयस्य स्थितेश्च ज्ञानस्य आधारेण छात्राः श्रुतस्य परिच्छेदस्य परिशिष्टम् अर्थम् अभिज्ञातुं शक्नुवन्ति। तथैव श्रुतानां वाक्यानां शब्दानां शब्दसमूहानां च सन्देशस्य घटकानाम् अर्थम् अभिजानन्ति। सन्देशस्य व्याख्यानस्य एवंविधः मार्गः अस्ति। इत्युक्ते पञ्चमः प्रश्नः वर्तते, विषयस्य स्थितेस्य ज्ञानस्य आधारेण छात्राणां श्रुतस्य परिच्छेदस्य विशिष्टम् अर्थम् अभिज्ञातुं शक्नुवन्ति। एकं परिच्छेदं वयं श्रावितवन्तः, तदनुगुणं तेषाम् अर्थमपि छात्राणां कृते वयं वदामः। तथैव श्रुतानां वाक्यानां शब्दानां शब्दसमूहानां च सन्देशस्य घटकानाम् अर्थम् अभिजानन्ति। पुनश्च यद् वयं तस्य प्रत्येकशब्दस्य अर्थमपि वयम् उक्तवन्तः, तस्य वाक्ये अपि व्यवहारं कृतवन्तः, एवं वयं किञ्चित् पाठितवन्तः। सन्देशस्य व्याख्यानस्य एवं विधः मार्गः अस्ति। यद् वयं सन्देशं प्रेषितवन्तः अनेन छात्राणां कृते, तादृशमार्गः कः इति प्रश्नः पृच्छति एव। अत्यन्तसरलः प्रश्नः, तथा किमपि नास्ति। प्रारम्भिकसमये छात्रान् वयं किम् उक्तवन्तः, वाक्यम् उक्तवन्तः, वाक्यकथनात् परं तत्र शब्दम् उक्तवन्तः, शब्दकथनात् परं तत्र वर्णं प्रति आगतवन्तः। एतादृशी पद्धति का पद्धति इति प्रश्नं करोति एव। अर्थात् प्रारम्भिकसमये विषयात् परं वाक्यं, वाक्यात् परं शब्दः, शब्दात् परं वर्णं प्रति वयम् आगच्छामः। एतादृशपद्धति का पद्धति इति प्रश्नं करोति। एतादृशी पद्धतिः भवति अधोगामी उपकौशलम्, अर्थात् उपरितः अधं प्रति आगच्छामः, यत्र आगच्छामः सा एव पद्धतिः भवति अधोगामी उपकौशलम् इति उच्यते एव। ऊर्ध्वगामी उपकौशलम् इत्युक्ते किं भवति, अर्थात् प्रारम्भिकसमये वर्णज्ञानं, वर्णज्ञानात् परं शब्दज्ञानं, शब्दज्ञानात् परं वाक्यज्ञानं, वाक्यज्ञानात् परं अनुच्छेदः अथवा परिच्छेदस्य ज्ञानम्। एकं प्रारम्भिकसमये वर्णं वदति, अ इति वर्णं वदति, अ इति वर्णं कथनात् परं अ इति वर्णं व्यवहृत्य पञ्चशब्दानां ज्ञानं ददाति। पञ्चशब्दानां ज्ञानात् परम् अ इति वर्णं व्यवहारं कृत्वा पञ्चवाक्यानि वदति।
पंचवाक्यानां कथनात् परम् अ इति वर्णं व्यवहृत्य एकं कथां श्रावयति। एषा कौशलं भवति ऊर्ध्वगामी पद्धति, अर्थात् ऊर्ध्वं प्रति गच्छामः, लक्ष्यम् अस्माकं वाक्यमस्ति, अतः तत्र ऊर्ध्वगामी पद्धतिः अस्ति, यतो हि वाक्यं बृहत्कायं भवति। अधोगामी वर्णः अधो भवति, लघु भवति, अतः सम्यक् उत्तरम् अधोगामी उपकौशलं भवति एव। परवर्ती प्रश्नः अस्ति षष्ठः प्रश्नः। छात्राणां भाषाविकासार्थं प्रतिपुष्टिकरणार्थम् अधोलिखितमार्गेषु कः श्रेयस्करः? छात्राणां भाषाविकासं कुर्मः, पुनश्च तेषां कृते प्रतिपुष्टिः दद्मः, फीड्बेक् दद्मः, अतः तेषु कः अत्र एकः उत्तमः मार्गः इति, श्रेयस्करमार्गः इति पृच्छति। छात्राणां त्रुटीनां झटिति एव शिक्षकेन संसूचनं। येषां छात्राणां भाषाव्यवहारः अत्यन्तसमस्यापूर्णः तेषाम् एव छात्राणां कृते प्रतिपुष्टिः करणीया। शिक्षकः त्रुटीनां विश्लेषणं कृत्वा संशोधनस्य कृते योग्ययोजनम् अवलम्बेत्, तथा च मातृभाषाणां व्यवहारकारणात् ये दोषाः दृश्यन्ते तेषां कृते औदासीन्यं पालयेत्। कक्षायां छात्राणां दोष आविष्कारेण तेषां मनः खिद्यते इति चिन्तयित्वा तेषां दोषाणां प्रति औदासीन्यं दर्शयेत्। सामान्यतया प्रश्नस्य अर्थं बोधयामि अहं। कश्चन छात्रः त्रुटिं करोति कक्षायां, तस्मिन् समये भवान् तस्य त्रुटिमार्जनाय, तस्य कृते फीड्बेक् प्रदानाय किं करिष्यति इति प्रश्नः अस्ति। छात्राणां त्रुटीनां झटिति एव शिक्षकेन संसूचनं। यदि छात्रः अशुद्धतां करोति, अनुक्षणमेव तस्य कृते वक्तव्यं समुचितमार्गः वा। येषां छात्राणां भाषाव्यवहारः अत्यन्तसमस्यापूर्णः तेषाम् एव छात्राणां कृते प्रतिपुष्टिः करणीया। ये खलु छात्राः अत्यन्तदुष्कराः सन्ति, येषाम् अधिकाधिकः भवति भाषाव्यवहारे, तेषां कृते वक्तव्यः वा। तृतीयविकल्पः अस्ति शिक्षकः त्रुटीनां विश्लेषणं कृत्वा संशोधनस्य कृते योग्यं योजनाम् अवलम्बेत्। कुत्र कुत्र छात्राः त्रुटिं कुर्वन्ति तद् अवलम्ब्य तदनुगुणमेव तेषां कृते व्यवस्था करणीया। अथवा पुनश्च तत्रैव अस्ति मातृभाषाणां व्यवहारकारणात् ये दोषाः दृश्यन्ते तेषां कृते औदासीन्यं पालयेत्। मातृभाषाकारणात् यथा उडियाभाषायां भवन्ति उत्कलीयछात्राः य ज एतयोः प्रयोगो सम्यक् रूपेण न कुर्वन्ति, अनुस्वारमस्य प्रयोगः सम्यक् रूपेण न कुर्वन्ति, तादृशानाम् अशुद्धतानाम् एव दूरीकरणीया। पुनश्च कक्षायां छात्राणां दोष आविष्कारेण मनः खिद्यते। यदि छात्राणां कृते वयं कक्षासु अशुद्धताविषये वदामः तेषां मनः दुःखितः भवति, अतः अशुद्धविषये न वदामः। सम्यक् उत्तरं यदि अत्र पश्यामः, अत्र सम्यक् उत्तरं भवति अस्माकं तृतीयविकल्पः एव। अर्थात् छात्राणाम् अशुद्धतां पश्यामः, तत्र मातृभाषासम्बन्धी दोषाः सन्ति तेषां वयं त्यजामः एव। सप्तमः प्रश्नः अस्ति पाठ्यपुस्तकात् बहिः गन्तव्यम् इत्युक्ते अर्थः। पाठ्यपुस्तकात् बहिः किञ्चित् गन्तव्यम् इत्युक्ते कः अर्थः? पाठ्यपुस्तकात् किञ्चित् ऊर्ध्वस्तरे पाठनं, पाठ्यपुस्तके यत् अस्ति तथा किञ्चित् अधिकं पठनीयम् अस्ति वा पाठनीयम् अस्ति। पाठ्यपुस्तकम् अतिरिच्य अन्यसंसाधनानां वितरणं, पाठ्यपुस्तकं परित्यज्य, पुस्तकं भवतु कृष्णफलकं सुधाखण्ड, एतान् परित्यज्य अन्येषां वयं प्रयोगं कुर्मः, अन्य उपकरणानि प्रयोगं कुर्मः। पाठ्यपुस्तकसमाप्तिः आवश्यकं न अत्यन्तम् आवश्यकं। पाठ्यपुस्तकस्य समाप्तिः एव न आवश्यकं भवति पाठ्यपुस्तकं बहिः गन्तव्यम् इत्युक्ते, अथवा एषः समीचीनः विकल्पः। पाठ्यपुस्तकानां काठिन्यस्तरः छात्राणां बोधयास्तरात् बहिः भवति। पाठ्यपुस्तकात् किं भवति? पाठ्यपुस्तकानां काठिन्यस्तरः अर्थात् कठिन्य यः अंशः भवति छात्राणाम् अतिरिच्य बहिर्गमनीयम्। एषः समीचीनः उत्तरः भवति। ये सम्यक् उत्तरं जानन्ति वक्तुम् अर्हन्ति। अत्र समीचीनः विकल्पः किं भवति? चर्चायाम् अत्र समीचीनः विकल्पः भवति पाठ्यपुस्तकम् अतिरिच्य अन्यसंसाधनानां वितरणं। पाठ्यपुस्तकान् तु पाठयामः, तेन सह एका कथां श्रावयामः। यदि विषययुक्ता भवति चेत् सा कथा, यदि छात्राणाम् अभिप्रेरणा प्रदातुं यदि कथा उत्तमा अस्ति तत् सा कथामपि तत्रापि श्रावयितुं शक्नुमः। अतः पाठ्यपुस्तकम् अतिरिच्य इत्युक्ते अन्यसंसाधनानां प्रयोगः इति वक्तुं शक्नुमः एव। भाषायाः एकस्य पाठस्य पाठनसमये शिक्षिका विज्ञानस्य सामाजिकविज्ञानस्य च पाठस्य उपयोगं कृत्वा तं पाठं पाठितुं छात्रः निर्दिशति, यतः इतरविषयस्य पाठस्य सम्बन्धः भाषा विषयस्य पाठने सह अस्ति। एवं विधः उपागमः कथ्यते। यदि भवन्तः NCF 2005 यदि भवन्तः पठितवन्तः तत्रापि भवन्तः जानन्ति एव NCF 2005 मध्ये किं कथ्यते? यदा कदापि भवन्तः छात्रान् पाठयन्ति तस्मिन् काले भवन्तः किं कुर्वन्तु, सम्पूर्णतया केवलं संस्कृतं पाठयन्ति चेत् संस्कृतमिति न, संस्कृतेन सह किञ्चित् सामाजिकविज्ञानं योजयन्तु,
संस्कृतेन सह किञ्चित् गणितं योजयन्तु यदि सम्भवति चेत्। अतः एवं प्रकारेण पाठनस्य मुख्यलक्ष्यम् अस्माकं किं भवति अथवा उपागमः किम् अस्ति। आन्तरिकविषयः, अपाठ्यक्रमभाषाः इति, बहुभाषाशिक्षणम् अथवा विषयभाषाशिक्षणं। समीचीनम् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति एव। अत्र समीचीन उत्तरं भवति आन्तरिकविषयः अर्थात् इंटरडिसिप्लिनरी, अर्थात् एकः विषयः अन्यविषयेन सह संश्लिष्टः अस्ति एव। अतः तस्मात् कारणात् किं भवति, आन्तरिकविषयः इति भवति। अर्थात् यदि चिन्तयन्तु संस्कृतविषयः आङ्ग्लविषयेन सह सम्पर्कितः अस्ति एव, संस्कृतविषयः ओडियाभाषया किञ्चित् सम्पर्कः अस्ति। अतः एकः विषयः यदि शिक्षकः पाठयति चेत् अन्यविषयेन सह किञ्चित् योजयित्वा पाठयति चेत् छात्राणां ज्ञानवर्धनं भवति। तथा करणीयम् अपि। नवमः प्रश्नः अस्ति सम्भाषणकौशलम् उत्कृष्टतया वर्धयितुं शक्यते। छात्राणां सम्भाषणकौशलं कथं वयम् उत्कृष्टतया वर्धयितुं शक्नुमः इति प्रश्नः अस्ति। यदि छात्राणां कृते दुरूह जटिलपाठान् पठितुम् अवसरः दीयते, यदि छात्रः शिक्षकेन प्रस्तुतम् आदर्शम् उच्चारणं शृणुयुः, प्रकृतजीवनपरिस्थिति भाव आदानप्रदानं यदि छात्रैः क्रियते, यदि छात्रः सम्भाषणसमये त्रुटिनिवारणं कुर्युः। चत्वारि विकल्पाः सन्ति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति। सम्भाषणकौशलं छात्रः कियत् वक्तुम् अर्हति, भाषणकौशलं तस्य कियत् अस्ति एतत् ज्ञातुं किं कर्तुं शक्नुमः इति प्रश्नः अस्ति। अत्र समीचीनम् उत्तरमस्ति प्रकृतजीवनपरिस्थितिमध्ये भाव आदानप्रदानं यदि छात्राणां कृते वयं वदामः, अर्थात् स्वजीवने सः किं करोति, तस्य लक्ष्यं किम् अस्ति, एतस्मिन् विषये यदि सामान्यरूपेण पृच्छामः अथवा तस्य दिनचर्यामपि भवान् यदि पृच्छति, तेन अपि छात्रस्य ज्ञानवर्धनमपि भवति। अतः अधिकाधिक अस्माकं प्रयासः सर्वदा तथैव भवेत्, छात्राणां प्रकृतजीवनेन सह एव परिचितः एव, परिचयः प्रदानम् एव। अनेन छात्राणां भाषणकौशलस्य ज्ञानं वयं प्राप्तुं शक्नुमः। व्याकरण अधिगमने शिक्षार्थीनां लाभः भवति साक्षरतायां, शुद्धतायां, धाराप्रवाहे, शब्दज्ञाने। चत्वारि विकल्पाः सन्ति। अत्यन्तः सरलः प्रश्नः एव अस्ति। व्याकरणज्ञानेन कः लाभः इति प्रश्नः अस्ति। सरलम् एव प्रश्नमस्ति, अत्यन्तं सरलमेव उत्तरं भवति। व्याकरणस्य अधिगमनेन शिक्षार्थीनां शुद्धतायाम् एव लाभः भवति। यः व्याकरणं पठति सः शुद्धतां प्राप्नोति, अधिकाधिकं ज्ञानम् अपि प्राप्नोति। व्याकरणं नाम शब्दशास्त्रं भवति, तत्र शब्दस्य व्युत्पत्ति, उत्पत्ति, विच्छेद इत्यादि विषये भवति। अतः व्याकरण अधिगमनेन वयं शुद्धतां प्राप्नुमः। साक्षरतां कुतः प्राप्नुमः, यदि भाषणं लेखनकौशले वृद्धिः भवति चेत् वयं साक्षर अभवत् इति वदामः। पठने, भाषणे, लिखने, श्रवणे यदि दक्षता भवति चेत् धाराप्रवाहः इति वयं वक्तुं शक्नुमः। शब्दज्ञानं, भाषाज्ञानं भवति चेत् शब्दज्ञानम् अभवत् इति चिन्तयामः। किन्तु व्याकरणस्य लक्ष्यमस्ति शुद्धता एव। अत्र सम्यक् उत्तरं भवति शुद्धतायां। व्याकरणस्य अधिगमनेन शिक्षार्थीनां शुद्धता एव आगच्छति। परवर्ती प्रश्नः अस्ति पार्श्वे स्थितः यः सहपाठिने एकस्य वर्ष आदिनस्य स्व अनुभवविषये वर्णनं कर्तुं शिक्षिका छात्रेभ्यः निर्दिशति। एवं प्रकारकः अभ्यासः कक्षा कोलाहलमयं करिष्यति यदा ते वर्णनं करिष्यन्ति, अथवा तेषां विचाराणां मौखिक अभिव्यक्तिकरणे विकासः करिष्यति, कक्षायाम् अनुशासनहीनतां जनयिष्यति, पाठ्यपुस्तकस्य निरसतां दूरीकरिष्यति। अत्र भवन्तः द्रष्टुम् अर्हन्ति त्रयः अशुद्धविकल्पाः सन्ति। यथा यदि छात्राणां कृते मौखिक अभिव्यक्तिनिमित्तं यदि वयम् आदेशं दद्मः, तत्र अस्माकं लक्ष्यं किम् अस्ति, तेषां मौखिक अभिव्यक्तिकरणे अस्माकं लक्ष्यम् अस्ति। छात्राः कथम् अधिकाधिक उत्तराणि वदिष्यन्ति, तेषां वाक्यशुद्धता कथम् आगमिष्यति, तदेव अस्माकं लक्ष्यम् अस्ति। अतः अत्र सम्यक् उत्तरं भवति द्वितीयविकल्पः, तेषां विचाराणां मौखिक अभिव्यक्ति विकास, अर्थात् छात्राः अधिकाधिक कथं वाक्यानि वदिष्यन्ति तदेव अस्माकं लक्ष्यम् अस्ति। छात्राणां वर्णनेन कक्षा कोलाहलः न भवति, कक्षायाम् अनुशासनहीनतया नष्टं न भवति, पाठ्यपुस्तकपठनस्य निरसतामपि दूरमात्र न भवति, पाठ्यपुस्तकम् इतोपि सरलं भवति, इतोपि छात्राः भागं गृह्णन्ति। परवर्ती प्रश्नः अस्ति लेखनस्य प्रक्रिया उपगमः अर्थात् अप्रोच अन्वेष्टितानि करोति, सम्पादनं, विचारविमर्शं, संशोधनं, प्रारूपनिर्माणम्। अर्थात् अत्र प्रश्नः अस्ति यदि भवन्तः किं कुर्वन्ति,
किमपि लेखनस्य सिद्धतां कुर्वन्ति, लेखनस्य प्रक्रियां निर्माति, एकं विषयं लेखितुम् इच्छन्ति, तदर्थं भवन्तः किं किं कुर्वन्ति? यदि चर्चयामः चेत् अत्र समीचीनं विकल्पः भवति द्वितीयविकल्पः। प्रारम्भिकसमये विचारविमर्श, वयं यत् किमपि चिन्तितवन्तः तद् विचारम् अस्माकं मनसि यत् अस्ति, अर्थात् अहं लेखितुम् इच्छामि रथयात्रासम्पर्के, अतः रथयात्रासम्पर्के प्रारम्भिकसमये अहं चिन्तयामि। द्वितीय किं करोमि? क्षम्यतां, चतुर्थविकल्पः एव अस्ति। प्रारम्भिकसमये किं भवति? विचारविमर्शं भवति, चिन्तनं भवति, अहं किं लेखितुम् इच्छामि रथयात्राविषये, तदेव अहं चिन्तयामि प्रारम्भिकसमये। द्वितीयस्तरे किं करोमि? प्रारूपनिर्माणं, रथयात्राविषये किं किं मम लेखनीयम्, उपक्रमलेखनीयं, रथयात्रा कुत्र भवति, कदा भवति, एतस्मिन् विषये अहं ड्राफ्ट् निर्माणं करोमि, अर्थात् प्रारूपं निर्मामि, कदा भवति, कथं भवति, रथयात्रा कदा आरम्भः अभवत्, इदानीं पर्यन्तं कदा कदा रथयात्रा न अभवत्, एतत् सर्वं प्रारूपं ड्राफ्ट् निर्माणं करोमि। तृतीयोपरान्ते किं करोमि? संशोधनम्, अर्थात् इदानीम् एतत् सर्वं तु अभवत् एव, इदानीं संशोधनं, कुत्रचित् अशुद्धताम् अभवत् वा, रथयात्रायाः नाम कस्मिंश्चित् वर्षे न अभवत् चेत् तत्र कुत्रचित् अशुद्धतां कृतवान् वा, एतस्य संशोधनं करोमि तृतीयस्थाने। चतुर्थस्थाने एडिटिङ्ग् करोमि, अर्थात् लेखनम् अभवत्, अनन्तरम् एडिटिङ्ग् इदानीं करोमि। यत्र यत्र व्याकरणगत अशुद्धतयः सन्ति तत्र एव किञ्चित् सामान्यतया निवारणं करोमि। अतः अत्र सम्यक् विकल्पः अस्ति चतुर्थविकल्पः एव। परवर्ती प्रश्नं प्रति गच्छामः। स्वस्य सर्वोत्कृष्टानि पञ्चवस्तूनि स्वपत्राधाने स्थापयितुम् अन्यानि च अपसारयितुम् इति एका भाषा अध्यापिका छात्रा निर्दिशति। अनन्तरं पञ्चानां वस्तूनां चयनविषये चिन्तनं कर्तुं तान् पृच्छति। एवं विधं चिन्तनम् अस्ति। सामान्यरूपेण वदामि, पुनरेकवारं स्पष्टतां कारयामि, भवन्तः पुनश्च एकवारं शृण्वन्तु। अत्र वदति स्वस्य उत्कृष्टानि पञ्चवस्तूनि स्वपत्राधाने स्थापयितुम् अन्यानि च अपसारयितुम् इति एका अध्यापिका छात्रां निर्देशति। अर्थात् प्रियवस्तूनि स्वीकरोतु, ततः पञ्चवस्तूनि स्वस्य स्यूते स्थापयतु, अन्यान् वस्तून् त्यजतु इति शिक्षिका वदति। अनन्तरं पञ्चानां वस्तूनां चयनविषये चिन्तनं कर्तुं तान् पृच्छति। पुनश्च वदति किमर्थम् एतानि पञ्चवस्तूनि भवन्तः स्वीकृतवन्तः, तस्मिन् विषये भवन्तः वदन्तु इति। एवं विधं चिन्तनम् अस्ति। एवं किमर्थं शिक्षिका वदति? समकक्ष आकलनं, स्वयम् आकलनं, अध्यापकेन आकलनं, समेकितम् आकलनम् इति। उदाहरणम् एकं वदामि, अत्र भवन्तः सामान्यरूपेण ज्ञातुम् अर्हन्ति। अत्र समीचीनम् उत्तरं तथा पूर्वं वदामि, सेल्फ् असेस्मेण्ट् इति। अर्थात् छात्राणां कृते वयं प्रश्नान् दद्मः, छात्राः प्रश्नानाम् उत्तराणि लिखन्ति, अनन्तरं तेषां कृते वयं वदामः भवन्तः एतस्य मूल्याङ्कनं कुर्वन्तु इति। एतत् किमस्ति? सेल्फ् असेस्मेण्ट्। तथैव छात्राणां कृते वयं वदामः वस्तूनि स्वीकुर्वन्तु, पञ्चवस्तूनि तथा स्थापयन्तु स्वस्य स्यूते, अनन्तरं पृच्छामः किमर्थम् एतानि पञ्चवस्तूनि भवन्तः स्वस्य स्यूते स्थापितवन्तः, तदा छात्रः तत्र किम् उत्तरं प्रददाति, तदैव अस्ति सेल्फ् असेस्मेण्ट् एव। चतुर्दशप्रश्नः अस्ति। अधोलिखितसंसाधनेषु प्राथमिकस्तरे भाषा अधिगमस्य कृते किं सर्वाधिकं महत्त्वपूर्णं? बालसाहित्यं, वृत्तपत्रं, सङ्गणकं, कक्षापरिवेशवस्तूनि इति। चत्वारि विकल्पाः एव सन्ति एव। वयं वक्तुं शक्नुमः अधोलिखिते संसाधनेषु प्राथमिकस्तरे भाषा अधिगमनिमित्तं सर्वाधिकं महत्त्वपूर्णम् अस्ति बालसाहित्यम् एव। छात्राणां कृते अत्यन्तम् उपयोगम् अस्ति। छात्राः कथां श्रोतुम् इच्छन्ति, सङ्गणकं चालयितुं ते न इच्छन्ति एव, न्यूस् पेपर् अपि ते न इच्छन्ति, वृत्तपत्रं, पुनश्च कक्षापरिवेशवस्तूनि इच्छन्ति, न इच्छन्ति इति न, किन्तु तथा न इच्छन्ति यथा ते कथाः, कविताः, अभिनयगीतानि इच्छन्ति। अतः समीचीनविकल्पः अत्र भवति बालसाहित्यम् इति। पञ्चदशप्रश्नः अस्ति। छात्राणां मौखिककौशलविकासार्थम् अधोलिखितेषु कः कार्यकलापः सर्वं न्यूनं महत्त्वपूर्णम् आवहति? एकस्य वस्तुनः वर्णनं, स्वशब्दे कथाकथनं, शिक्षकम् अनुकथयः पुनरुच्चारणम्, एकस्य घटनाक्रमस्य वर्णनं। चत्वारि विकल्पाः एवं प्रकारेण सन्ति एव। समीचीनं विकल्पं ये जानन्ति ते वक्तुम् अर्हन्ति एव। छात्राणां मौखिककौशलविकासार्थं, छात्राणां मौखिकज्ञानाय विकासे वयं किं कर्तुम् उपयुक्तकार्यकलापः कः अस्ति इति प्रश्नं करोति। सर्वन्यूनं महत्त्वं कार्यकलापः सर्वन्यूनं महत्त्वम् आवहति इति प्रश्नं करोति। एकस्य वस्तुनः वर्णनम्, अत्र तु एषा तु उत्तमप्रक्रिया अस्ति। स्वशब्दे कथाकथनम्, एषा अपि उत्तमप्रक्रिया अस्ति। शिक्षकम् अनुकथय पुनरुच्चारणं, शिक्षकस्य कथनात् परं पुनः वदतु एषा कथा इति पुनरावृत्तिं कुर्मः चेत् तत्र कदाचित् कष्टं छात्राः अनुभवन्ति। अतः समीचीनविकल्पः अत्र अस्ति तृतीयविकल्पः एव।
एकस्य घटनाक्रमस्य वर्णनम् एषापि सरलं भवति छात्राणां कृते। अतः सम्यक् विकल्पः शिक्षकम् अनुकथया पुनरुच्चारणम् एव। एतत् तु आसीत् एतावत्पर्यन्तं संस्कृतपेडागोजि सम्पर्के। इदानीं वयं सामान्यरूपेण अनुच्छेदसन्दर्भे पश्यामः। अनुच्छेदात् पूर्वं भवन्तः अनुच्छेदं पठन्तु इति निवेदनम् अस्ति। प्रथमः प्रश्नः अस्ति, किमर्थं जलदाने चमत्कारस्य सङ्कोचः चर्मकारस्य सङ्कोचः आसीत्? अनुच्छेदं पठन्तु, अनेन एव भवन्तः अनुच्छेदप्रश्नानाम् उत्तरं दातुम् अर्हन्ति। किमर्थं जलदाने चर्मकारस्य सङ्कोचः आसीत्? सः निम्नकुलीयः आसीत् इति मत्वा, पापपुण्यादिविषये तस्य चिन्ता न आसीत् इति, तदर्थं जलम् अशुद्धं स्यात् इति, महात्मनः जलस्य आवश्यकता नास्ति इति। सम्यक् उत्तरम् अत्र भवति, सः निम्नकुलस्य आसीत्, अतः सः मुनेः जलं दातुं न इच्छते एव। हसता महात्मना किम् उक्तं? हसता महात्मना अर्थात् हसित्वा महात्मा किम् अवदत्? अत्र पानाय जलं लभ्यते वा? किमर्थं जलदाने सङ्कोचः? पापपुण्यादिविषये भवतः महती चिन्ता, इदानीं जलदाने न कापि आपत्ति। सम्यक् उत्तरं यदि चर्चयामः, अत्र सम्यक् उत्तरं भवति, किमर्थं जलदाने सङ्कोचः करोति इति मुनिः चर्मकारस्य कृते एव वदति। महात्मनः उक्त्यानुसारं किं शुद्धम् अस्ति? स्पृश्यास्पृश्यभेद ईश्वरेण निर्मितः, अस्पृश्यभेदः ईश्वरेण न निर्मितः, तत्र श्रद्धा करणीया। स्पृश्यास्पृश्यभेदः मनुष्येण कल्पितः, तत्र श्रद्धा न करणीया। पुनश्च अग्रे अस्ति, स्पृश्यास्पृश्यं भेद न केनपि कल्पितः, अतः यथास्ति इति पालनीयम्। स्पृश्यास्पृश्यभेद मनुष्येण कल्पितः, अतः श्रद्धा करणीया। अत्र मुनिः किं वदति? तृतीयविकल्पः शुद्धं भवति। स्पृश्य अस्पृश्यभेदः न केनापि कल्पितः, न तु मनुष्येण कल्पितः, न तु ईश्वरेण कल्पितः, अतः यथास्थितिं पालनीयम्, अतः आवश्यकतानुगुणं पालनीयम् इति महात्मा वदति। परवर्ती नवदश प्रश्नः अस्ति, स्पृश्यास्पृश्यभेदः मानवेन कल्पितः इति वाक्यस्य वाच्यपरिवर्तनेन भवेत्। स्पृश्या अस्पृश्यभेदः मानवेन कल्पितः इति वाक्यस्य वाच्यपरिवर्तनं किं भवति? स्पृश्या अस्पृश्यभेदं मानवेन कल्पितवन्तः, स्पृश्य अभेदं मानवेन कल्पितवान्, स्पृश्यास्पृश्यभेदेन मानवः कल्पितः, स्पृश्यास्पृश्यभेदाय मानवः कल्पिताः। एतत् दर्शनात् पूर्वं किञ्चित् अशुद्धम् उत्तरं भवन्तः द्रष्टुम् अर्हन्ति। अत्र प्रथमः चतुर्थः न भवति, यतोहि वाक्यम् एतदेव एकवचने अस्ति, अत्र बहुवचने अस्ति। मानवाः इति न भवति, मानवैः कदाचित् भवति, अथवा मानवः भवति, अतः अत्र बहुवचने अस्ति, अतः प्रथमं चतुर्थः अशुद्धं भवति। अयं वाक्यः अतीतकालं नयति, अतः इदं वाक्यम् अतीतकालं गच्छति, अतः द्वितीयविकल्पमपि अशुद्धम्, अतः शुद्धम् उत्तरं भवति तृतीयविकल्पः एव। स्पृश्यास्पृश्यभेदेन मानवः कल्पितः एवं शुद्धम् उत्तरं भवति। परवर्ती प्रश्नं प्रति गच्छामः। अतः स अग्रे प्रसारितं हस्तं पृष्ठतः कृतवान् इति वाक्ये विशेषणं पदं किम्? पुनरेकवारं पठामि वाक्यम्। अतः स अग्रे प्रसारितं हस्तं पृष्ठतः नीतवान्, अत्र विशेषणं पदं किम् अस्ति? अतः प्रसारितं हस्तं सः। सम्यक् उत्तरं भवति अत्र प्रसारितम् इति। प्रसारितं हस्तं, विशेष्यपदं हस्तम् अस्ति, प्रसारितम् इति तस्य विशेषणं भवति। अतः अव्ययपदम् अस्ति, सः इति अत्र कर्ता भवति। परवर्ती प्रश्नं प्रति गच्छामः। महोदयः, इदानीं मया भवान् स्पृष्टुम् अहम् इति कः कस्मै उक्तवान्? चर्मकारः महात्मने। चर्मकारः महात्मने, चर्मकारः स्वपत्न्यै, महात्मा चर्मकाराय, महात्मा चर्मकारपत्न्यै। अत्र सम्यक् उत्तरं भवति। यदि भवन्तः अनुच्छेदं पठितवन्तः चेत् उत्तरं प्रदातुम् अर्हन्ति। महात्मा चर्मकाराय वदति, महोदय इदानीम् अहं भवान् स्पृष्टुम् अर्हामि इति। परवर्ती प्रश्नं गच्छामः। चर्मकारः पाकसज्जीकरणाय पत्नीं सूचयितुं गमनसमये कीदृशः आसीत्? आनन्दितः, भ्रमितः, दुःखितः, उदासीनः। अत्र सम्यक् उत्तरं भवति, सः आनन्दितः एव आसीत्। यदा सः भोजनं पाकादि निर्मातुं गच्छति तस्मिन् काले सः किं भवति? अत्यन्त आनन्दितः भवति, यतोहि मुनेः भोजनं कर्तुम् इच्छति, अतः सः अत्यन्त आनन्दितः भवति। आर्य, किम् अत्र पानाय जलं लभ्यते इति प्रश्नः केन पृष्टः? चर्मकारेण, महात्मना।
ग्रामजनी चर्मकारकुलेन। समीचीन उत्तरं भवति अत्र महात्मना एव पृच्छति आर्य किम् अत्र पानाय जलं लभ्यते। परवर्ती प्रश्नं गच्छामः। पुनश्च एकः अनुच्छेदः अस्ति। अनुच्छेदं भवन्तः सम्यक् रूपेण पश्यन्तु अथवा स्क्रीन्शाट् स्वीकुर्वन्तु। तदुपरान्त एव प्रश्नानाम् उत्तरं कर्तुम् एव आगच्छन्ति चेत् समीचीनं भवति एव। गच्छामः इदानीं पश्यामः पुनरेकवारं। करोलिना इति नामधेया महिला कस्मात् देशात् आगता? चीनदेशात्, होलाण्डदेशात्, पोलाण्डदेशात्, जापानदेशात्। समीचीनम् उत्तरं यदि पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति पोलाण्डदेशात् एव सा आगच्छति, करोलिना नाम्ना महिला। किं व्याकरणदृष्ट्या उचितम्? अहं भारतम् अतीव स्निहामि, अहं भारते अतीव स्निहामि, अहं भारताय अतीव स्निहामि, अहं भारतात् अतीव स्निहामि। सम्यक् उत्तरं भवति द्वितीयविकल्पः अहं भारते अतीव स्निहामि। यतोहि स्निधातुयोगे सर्वदा सप्तमी विभक्ति भवति। यत्र स्नेहः भवति तत्र सप्तमी विभक्ति भवति। अतः सम्यक् उत्तरं भवति अहं भारते अतीव स्निहामि। मनागापि उपद्रव्यम् अकुर्वाणा शान्ता इमे भारतीयाः इति वाक्ये मनागपि इत्यस्य आशयः किम् अस्ति? किञ्चिदपि, वध्यपि, किमपि न, बहु किमपि। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। मनागमापि इति शब्दस्य अर्थं भवति बहु किमपि। मनागपि अर्थात् मनात् अधिकम् अपि, मने आगतात् अधिकम् अपि अर्थात् बहु किमपि इति शुद्धम् उत्तरं भवति। यूरोपदेशान् अमेरिकादेशं च दृष्ट्वा पुनः भारतस्य वैशाल्यं वीक्ष्य करोलिनायाः मनसि किम् उद्धृतम्? आश्चर्यं, खेदं, हर्षं, नैरास्यं। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। यूरोपदेशान् अमेरिकादेशान् च दृष्ट्वा पुनः भारतस्य वैशाल्यं वीक्ष्य करोलिना मनसि आश्चर्यम् एव उद्धृतम् अभवत् एव। करोलिनायाः विवाहः केन सह अभवत्? करोलिनायाः विवाहः केन सह अभवत् इति प्रश्नः अस्ति एव। अत्र समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। विवेकानन्देन सह, अनुरागो स्वामिना सह, रामानुजेन सह, चन्द्रस्वामिना सह। अत्र समीचीनम् उत्तरं भवति प्रथमविकल्पः तु अशुद्धं भवति, अतः शुद्धम् उत्तरम् भवति अनुराग गोस्वामिना सह एव करोलिनायाः विवाहः भवति। करोलिने इतोपि किं त्वं भारते निवसति इति के पृच्छन्ति करोलिनां? यूरोपदेशीयाः, भारतदेशीयाः, करोलिनेयाः पति, पिता। समीचीनम् उत्तरम् अत्र भवति यूरोपदेशीयाः पृच्छन्ति। यतो हि यूरोपदेशात् सा आगच्छति, अतः सा पृच्छति एव यूरोपदेशीयाः किं करोलिना इतोपि भवती भारते निवसितुम् इच्छति? लब्धजन्मनाम् इति समस्तपदस्य विग्रहः स्यात्। लब्धजन्म येन सह तं, लब्धजन्म यस्य सह तं, लब्धानं यं न तं, लब्धस्य जन्म तं। समीचीनम् उत्तरं भवति लब्धं जन्म येन सह तं। शुद्धम् उत्तरमस्ति अत्र लब्धजन्मनम् इति पदस्य अत्र भवति शुद्धम् उत्तरं लब्धजन्म येन सह। मित्राणि, एते एव अद्यतन केचन अत्यन्तं महत्त्वपूर्णप्रश्नाः आसन्, येषां विषये वयम् अत्र सम्प्रति चर्चां कृतवन्तः। पुनः मिलामः इतोपि नवसत्रे। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि।